ॐ नमो भगवते वासुदेवाय। अथ श्रीमन्महर्षिकृष्णद्वैपायनप्रणीतं श्रीमद्भागवतमहापुराणम्। अथ माहात्म्यप्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरया जुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनमभिवाद्य महामतिं कथामृतरसास्वादकुशलः शौनकोऽब्रवीत्। शौनक उवाच। अज्ञानध्वान्तविध्वंस कोटिसूर्यसमप्रभ सूताख्याहि कथासारं मम कर्णरसायनम्। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवैः क्रियते कथम्। इह घोरे कलौ प्रायो जीवश्चासुरताङ्गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां यद्भवेच्छ्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत् साधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरदृस्वर्गसम्पदं प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगिदुर्लभम्। सूत उवाच। प्रीतिः शौनकचित्ते ते ह्यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनम्। भक्त्योघवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहन्तेऽभिधास्यामि सावधानतया शृणु। कालव्यालमुखग्रासत्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौ कीरेण भाषितम्। एतस्मादपरं किञ्चिन्मनःशुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते शुके सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। शुकं नत्वा वदन् सर्वे स्वकार्यकुशलास्सुरा कथासुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथा लोके क्व काचः क्व मणिर्महान् ब्रह्मरातो विचार्यैवं तदा देवाञ्जहासः। अभक्तास्तांश्च विज्ञाय न ददौ स कथामृतं श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुराधातापि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत्साधनान्यजः। लघून्यन्यानि जातानि गौरवेणैदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ। पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकम्। सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकम्। सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः। यद्यपि ब्रह्मसम्बन्धाच्छ्रुतमेतत्सुरर्षिणा सप्ताहश्रवणविधिः कुमारैस्तस्य भाषितः। शौनक उवाच। लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च विधिस्रवे कुतः प्रीतिः संयोगः कुत्र तैः सह। सूत उवाच। अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं। शुकेन मम यत्प्रोक्तं रहशिष्यं विचार्य च। एकदा हि विशालायां चत्वार ऋषयो मलाः सत्सङ्गार्थं समायाता ददृशुस्तत्र नारदम्। कुमारा ऊचुः। कथं ब्रह्मन्दीनमुखः कुतश्चिन्तातुरो भवान्। त्वरितं गम्यते कुत्र कुतश्चागमनं तव। इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः। तवेदं मुक्तसङ्गस्य नोचितं वद कारणम्। नारद उवाच। अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति। पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम्। एवमादिषु तीर्थेषु भ्रममाण इतस्ततः। नापश्यं कुत्रचिच्छर्म मनस्सन्तोषकारकं। कलिना धर्ममित्रेण धरेयं बाधिताधुना। सत्यन्नास्ति तपःशौचं दयादानन्न विद्यते। उदरं हरिणो जीवा वराकाः कूटभाषिणः। मन्दाः सुमन्दमतयो मन्दभाग्याह्युपद्रुता। पाखण्डनिरताः सन्तो विरक्ताः सपरिग्रहा। तरुणी प्रभुता गेहे श्यालको बुद्धिदायकः। कन्या विक्रयणो लोभाद्दम्पतीनां च कल्कनम्। आश्रमायवनैरुद्धास्तीर्थानि सरितस्तथा। देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशः। न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः। कलिदावानलेनाद्य साधनं भस्मताङ्गतम्। अट्टशूला जनपदा शिवशूलाद्विजातयः। कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह। एवं पश्यन् कलेर्दोषान् पर्यटन्नवनीमहं। यामुनन्तटमापन्नो यत्र लीला हरेरभूत्। तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वरा। एका तु तरुणी तत्र निषण्णा खिन्नमानसा। वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ। शुश्रूषन्ति प्रबोधन्ति रुदती च तयोः पुरः। दशदिक्षु निरीक्षन्ति रक्षितारन्निजं वपुः। वीज्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः। दृष्ट्वा दूराद्गतः सोऽहं कौतुकेन तदन्तिकं। मां दृष्ट्वा चोत्थिता बाला विह्वला चाब्रवीद्वचः। बालोवाच। भो भोः साधोक्षणं तिष्ठ मच्चिन्तामपि नाशय। दर्शनं तव लोकस्य सर्वथा गहरं परम्। बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति। यदा भाग्यं भवेद्भूरि भवतो दर्शनं तदा। नारद उवाच। कासि त्वं का विमौचे मा नार्यः काः पद्मलोचनाः। वद देवि सविस्तारं स्वस्य दुःखस्य कारणम्। बालोवाच। अहं भक्तिरिति ख्याता इमौ मे तनयौ मतौ। ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ। गङ्गाद्याः सरितश्चेमा मत्सेवार्थं समागता। तथापि न च मे श्रेयः सेविता यासुरैरपि। इदानीं शृणु मद्वार्तां सचित्तस्त्वं तपोधन। वार्ता मे वितताप्यस्ति तां श्रुत्वा सुखमावह। उत्पन्ना द्रविडे साहं वृद्धिं कर्णाटके गता। क्वचित् क्वचिन्महाराष्ट्रे गुर्जरे जीर्णतां गता। तत्र घोरकलेर्योगात् पाखण्डैः खण्डिताङ्गका। दुर्बला हञ्चिरं याता पुत्राभ्यां सह मन्दताम्। वृन्दावनं पुनः प्राप्य नवीनेव सुरूपिणी। जाताहं युवती सम्यक् पृष्ठरूपा तु साम्प्रतम्। इमौ तु शयितावत्र सुतौ मे क्लिश्यतश्रमात्। इदं स्थानं परित्यज्य विदेशं गम्यते मया। जरठत्वं समायातौ तेन दुःखेन दुःखिता। साहन्तु तरुणी कस्मात् सुतौ वृद्धा विमौ कुतः। त्रयाणां सहचारित्वाद्वैपरीत्यं कुतस्थितं। घटते जरठा माता तरुणौ तनयाविति। अतः शोचामि चात्मानं विस्मयाविष्टमानसा। वद योगनिधे धीमन् कारणं चात्र किं भवेत्। नारद उवाच। ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवानघे। न विषादस्त्वया कार्यो हरिष्यन्ति करिष्यति। सूत उवाच। क्षणमात्रेण तज्ज्ञात्वा वाक्यमूचे मुनीश्वरः। नारद उवाच। शृणुष्वावहिता बाले युगोऽयं दारुणः कलिः। तेन लुप्तः सदाचारो योगमार्गस्तपांसि च। जना अघासुरायन्ते शाठ्यदुष्कर्मकारिणः। इह सन्तो विषीदन्ति प्रहृष्यन्ति ह्यसाधवः। धत्ते धैर्यं तु यो धीमान् सधीरः पण्डितोऽथवा। अस्पृश्यानवलोक्येयं शेषभारकरीधरा। वर्षे वर्षे क्रमाज्जाता मङ्गलन्नापि दृश्यते। न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम्। उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता। वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी न वा। धन्यं वृन्दावनन्तेन भक्तिर्नृत्यति यत्र च। अत्रेमौ ग्राहका भावान्न जरामपि मुञ्चतः। किञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्यते नयोः। भक्तिरुवाच। कथं परीक्षिता राज्ञा स्थापितो ह्यशुचिः कलिः। प्रवृत्ते तु कलौ सर्वसारः कुत्र गतो महान्। करुणापरेण हरिणाप्यधर्मः कथमीक्ष्यते। इमं मे संशयं छिन्धि त्वद्वाचा सुखितास्म्यहम्। नारद उवाच। यदि पृष्टस्त्वया बाले प्रेमतः कुरु। सर्वं वक्ष्यामि ते भद्रे कश्मलं ते गमिष्यति। यदा मुकुन्दो भगवान् क्ष्मां त्यक्त्वा स्वपदं गतः। तद्दिनात् कलिरायातः सर्वसाधनबाधकः। दृष्टो दिग्विजये राज्ञा दीनवच्छरणं गतः। न मया मारणीयोऽयं सारङ्ग इव सारभुक्। यत्फलं नास्ति तपसा न योगेन समाधिना। तत्फलं लभते सम्यक् कलौ केशवकीर्तनात्। एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुरातस्थापितवान् कलिजानां सुखाय च। कुकर्माचरणात् सारः सर्वतो निर्गतोऽधुना। पदार्थाः संस्थिता भूमौ बीजहीनास्तुषा यथा। विप्रैर्भागवती वार्ता गेहे गेहे जने जने। कारिता कणलोभेन कथासारस्ततो गतः। अत्युग्रभूरिकर्माणो नास्तिका रौरवाजना। तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः। कामक्रोधमहालोभतृष्णाव्याकुलचेतसः। तेऽपि तिष्ठन्ति तपसि तपःसारस्ततो गतः। मनसश्चाजयाल्लोभाद्दम्भात् पाखण्डसंश्रयात्। शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतं। पण्डितास्तु कलत्रेण रमन्ते महिषा इव। पुत्रस्योत्पादने दक्षा अदक्षा मुक्तिसाधने। न हि वैष्णवता कुत्र सम्प्रदायपुरस्सरा। एवं प्रलयतां प्राप्तो वस्तुसारस्थले स्थले। अयं तु युगधर्मो हि वर्तते कस्य दूषणम्। अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः। सूत उवाच। इति तद्वचनं श्रुत्वा विस्मयं परमं गता। भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक। भक्तिरुवाच। सुरर्षे त्वं हि धन्योऽसि मद्भाग्येन समागतः। साधूनां दर्शनं लोके सर्वसिद्धिकरं परम्। जयति जगति मायां यस्य कायाधवस्ते। वचनरचनमेकं केवलं चाकलय्य। ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं। सकलकुशलपात्रं ब्रह्मपुत्रन्नतास्मि। ॐ इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिनारदसमागमो नाम प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु।